संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आपने पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि, अधः इन सब दिशा संबंधी अव्ययों का प्रयोग जान लिया है। इस पाठ में हम पंचमी विभक्ति का विशेष अभ्यास करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। वयं पूर्वतन पाठे पुरतः, पृष्ठतः, वामतः, दक्षिणतः इत्यादीनाम् अभ्यासं कृतवन्तः स्मः। अर्थः ज्ञातः एव। पुनः एकवारं तस्य विषये वयम् अभ्यासं कुर्मः। भवत्याः नाम किम्? मम नाम लक्ष्मी। लक्ष्मीः। लक्ष्मीः कुत्र अस्ति? लक्ष्मीः मम पुरतः अस्ति। पुरतः अस्ति। भवत्याः नाम किम्? मम नाम अहल्या। अहल्या कुत्र अस्ति? अहल्या मम पृष्ठतः अस्ति। बहु समीचीनं। भवतः नाम किम्? मम नाम विनोदः। विनोदः। विनोदः कुत्र अस्ति? विनोदः मम पृष्ठतः अस्ति। भवतः नाम दिलीपः। दिलीपः कुत्र अस्ति? दिलीपः मम पुरतः अस्ति। बहु समीचीनं। भवत्याः नाम किम्? मम नाम प्रिया। भवतः नाम किम्? मम नाम श्रवन्तः। श्रवन्तः। श्रवन्तः मम दक्षिणतः अस्ति। प्रिया मम वामतः अस्ति। दक्षिणतः वामतः। आकाशः कुत्र अस्ति? भूमिः कुत्र अस्ति? उपरि, अधः। ध्वनिमुद्रिका, अमरकोश ध्वनिमुद्रिका कुत्र अस्ति? तत्र कुत्र अस्ति? संगणकस्य उपरि अस्ति। संगणकस्य उपरि अस्ति। इदानीम् अन्यम् अभ्यासं कुर्मः। अत्र एकं चित्रम् अस्ति। चित्रे एकः पुरुषः अस्ति। देवालयः अस्ति। देवालयः कुत्र अस्ति? देवालयः पुरुषस्य पृष्ठतः अस्ति। शकटः कुत्र अस्ति? शकटः पुरुषस्य पुरतः अस्ति। विद्यालयः कुत्र अस्ति? विद्यालयः पुरुषस्य दक्षिणतः अस्ति। वसतिमन्दिरं कुत्र अस्ति? वसतिमन्दिरं पुरुषस्य वामतः अस्ति। शकटः अस्ति। कुक्कुरः अस्ति। कुक्कुरः कुत्र अस्ति? कुक्कुरः शकटस्य अधः अस्ति। फलं कुत्र अस्ति? फलं शकटस्य उपरि अस्ति। अहम् इतः तत्र गच्छामि। इतः तत्र गच्छामि। अहम् इतः तत्र गच्छामि। प्रसन्न उत्तिष्ठतु। भवान् ततः अत्र आगच्छतु। कूपी अस्ति। इतः नयतु। इतः नयतु। प्रसन्नः कूपीम् इतः नयति। भवान् ततः आनयतु। ततः आनयतु। कूपीम् आनयतु। धन्यवादः। गच्छतु। तत् किम्? धनस्यूतः। ओ, धनस्यूतः। धनस्यूतं ततः अत्र प्रेषयतु। प्रेषयतु। धनस्यूतः। बहु धनमस्ति। मम न आवश्यकम्। आगच्छतु। इतः नयतु। धन्यवादः। धन्यवाद। यहां से वहां से इस अर्थ में हम इतः ततः शब्द का प्रयोग करते हैं। जैसे इतः नयतु। इतः नयतु। प्रसन्नः कूपीम् इतः
नयति इतः नयतु अहम् इतः गच्छामि धनस्यूतं ततः अत्र प्रेषयतु ततः अत्र प्रेषयतु ततः पुस्तकम् आनयतु दण्डः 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 हस्ते अस्ति दण्डः हस्ततः पतति दण्डः हस्ततः पतति हस्ततः पतति चषकः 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 हस्ततः पतति चषकः कुतः पतति चषकः हस्ततः पतति उपनेत्रम् उपनेत्रम् उपनेत्रं हस्ततः उपनेत्रं हस्ततः न पतति फलं फलं वृक्षतः पतति फलं कुतः पतति फलं वृक्षतः पतति फलं कुतः पतति फलं वृक्षतः पतति अहं गृहतः आगच्छामि अहं गृहतः आगच्छामि भवान् कुतः आगच्छति अहं चित्रमन्दिरतः आगच्छामि भवान् कुतः आगच्छति अहं देवालयतः आगच्छामि भवती कुतः आगच्छति अहं मन्दिरतः आगच्छामि भवती कुतः आगच्छति अहं विद्यालयतः आगच्छामि आम् विद्यालयः विद्यालयतः चित्रमन्दिरं चित्रमन्दिरतः नगरं नगरतः ग्रामः ग्रामतः गृहं गृहतः ग्रन्थालयः ग्रन्थालयतः अरण्यम् अरण्यतः उज्जयिनी उज्जयिनीतः उज्जयिनीतः पुनः वदन्तु उज्जयिनी उज्जयिनीतः काशी काशीतः दिल्ली दिल्लीतः लखनऊ लखनऊतः चेन्नई चेन्नईतः विदेशः विदेशतः चंद्रलोकः चन्द्रलोकतः विद्यालयः विद्यालयतः ग्रन्थालयः ग्रन्थालयतः उज्जयिनी उज्जयिनीतः दिल्ली दिल्लीतः नगरं नगरतः पश्यन्तु विद्यालयः विद्यालयः विद्यालयतः ग्रन्थालयः ग्रन्थालयतः नगरं नगरं नगरतः ग्रामः ग्रामतः वनं वनतः अरण्यम् अरण्यतः स्वर्गः स्वर्गतः गृहं गृहतः काशी काशीतः उज्जयिनी उज्जयिनीतः देहली देहलीतः तत्र किमपि परिवर्तनं नास्ति पुल्लिङ्गशब्दे विद्यालयः विद्यालयतः नपुंसकलिङ्गशब्दे नगरं नगरतः ग्राम से, नगर से, वृक्ष से इत्यादि अर्थ में ग्रामतः, नगरतः, वृक्षतः रूप का प्रयोग होता है। राम, कृष्ण, ग्राम इन शब्दों के आगे तह जोड़ने से यह रूप बन जाता है। जैसे ग्रामतः नगरतः वृक्षतः अरण्यतः मंदिरतः वाटिकातः काशीतः दिल्लीतः। इदानीम्
एकम् एकं वाक्यं वदन्तु। भवती एकं वाक्यं वदतु। अहम् उद्यानतः आगच्छामि। न शृणोमि। उच्चैः वदतु। अहम् उद्यानतः आगच्छामि। उत्तमं। भवान् वदतु। अहं चित्रमन्दिरतः आगच्छामि। उच्चैः वदतु। अहं चित्रमन्दिरतः आगच्छामि। शुभांगी शनैः वदति। प्रसन्नः उच्चैः वदति। शुभांगी कथं वदति? शुभांगी शनैः वदति। प्रसन्नः कथं वदति? प्रसन्नः उच्चैः वदति। सर्वे उच्चैः वदन्तु। प्रसन्नः कथं वदति? प्रसन्नः उच्चैः वदति। शनैः वदन्तु। शुभांगी कथं वदति? शुभांगी शनैः वदति। बहु समीचीनम्। अहम् इदानीमेकं सुन्दरं संस्कृतगीतं श्रावयामि। सर्वे शृण्वन्तु। अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा। अवनितलं नीरभगीरथवं तोऽस्माकं वयं कृतनिर्धारा। वयं कृतनिर्धारा। कुक्कुरः भषति। कुक्कुरः कथं भषति? कुक्कुरः उच्चैः भषति। सिंहः गर्जति। सिंहः कथं गर्जति? सिंहः उच्चैः गर्जति। अन्य वाक्यानि वदन्तु। ट्रेन उच्चैः शब्दं करोति। रेलयानम् उच्चैः शब्दं करोति। बहु समीचीनम्। अन्ये? शिशुः उच्चैः रोदनं करोति। बहु समीचीनम्। जोर से, धीरे से, इस अर्थ में हम उच्चैः शनैः अव्ययों का प्रयोग करते हैं। अहं गच्छामि। अहं शीघ्रं गच्छामि। अहं मन्दम् आगच्छामि। मन्दम्। शीघ्रं मन्दम्। अर्थः ज्ञायते? उत्तिष्ठतु। आगच्छतु। एकं वाक्यं लिखतु। अहल्या लिखति। शीघ्रं लिखतु। शीघ्रं लिखतु। अहल्या शीघ्रं लिखति। अहल्या कथं लिखति? अहल्या शीघ्रं लिखति। धन्यवादः। वयम् इदानीम् एकां क्रीडां क्रीडामः। अहम् इदानीम् एतस्य गणस्य एकं सुधाखण्डं ददामि। एतस्य गणस्य एकं सुधाखण्डं ददामि। भवती सुधाखण्डं तस्यै ददातु। सा तस्यै ददातु। एवं दातव्यं। भवान् तस्मै ददातु। सः तस्मै ददातु। शीघ्रं दातव्यं। यः गणः शीघ्रं कार्यं समापयति तस्य जयः। किन्तु दानसमये शीघ्रम् इति वक्तव्यं। सुधाखण्डः भग्नः न भवेत्। ज्ञातम्? ज्ञातम्। आरम्भं कुर्मः। स्वीकरोतु। शीघ्रं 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 शीघ्रं। जल्दी, धीरे, इस अर्थ में हम शीघ्रम, मंदम अव्ययों का प्रयोग करते हैं। कुक्कुरः कथं भषति? कुक्कुरः उच्चैः भषति। सिंहः कथं गर्जति? सिंहः उच्चैः गर्जति। कथं गर्जति? कथं भषति? एवं प्रश्नं कुर्मः। कैसा? इस शब्द के लिए हम कथम शब्द का प्रयोग करके प्रश्न पूछ सकते हैं। मम केशालंकारः अस्ति।
केशालङ्कारः इदानीं मम केशालङ्कारः कथम् अस्ति सम्यक् नास्ति सम्यक् नास्ति कथमस्ति सम्यक् नास्ति अहं लिखामि अहं लिखामि न सम्यक् लिखामि सम्यक् लिखामि सम्यक् अस्ति सम्यक् अस्ति अहं सम्यक् लिखामि माधुरी सम्यक् गायति ठीक या अच्छा इस अर्थ में सम्यक शब्द का प्रयोग किया जाता है। अहं प्रातःकाले 6 वादने उत्तिष्ठामि अहं 6 वादने उत्तिष्ठामि भवती कदा उत्तिष्ठति अहं प्रातःकाले 5 उत्तिष्ठामि उत्तमं भवान् कदा उत्तिष्ठति अहं प्रातःकाले 6 वादने उत्तिष्ठामि बहु समीचीनम् उत्तमम् अहं 10 वादने भोजनं करोमि 10 वादने भोजनं करोमि भोजने अहम् अन्नं खादामि भवान् किं खादति अहं भोजनानन्तरम् आम्रफलं खादामि समीचीनं भवान् भोजने किं खादति अहं भोजने रोटिकां खादामि उत्तमं भवान् किं खादति अहं भोजने लड्डु खादामि उत्तमं लड्डुकं खादामि भवान् किं खादति अहं भोजनं रोटिकां खादामि भोजने रोटिकां खादामि भवान् किं खादति अहं भोजने अन्नं खादामि भवती किं खादति अहं भोजने फलं खादामि भवती किं खादति अहं भोजने पायसं खादामि अहं भोजने नावश्यकं वदतु भवती किं खादति अहं मोदकं खादामि उत्तमं भवती किं खादति अहं रोटिकां खादामि अहं सारं खादामि अहम् अन्नेन सह क्वथितं खादामि बहु समीचीनम् अहम् अन्नेन सह क्वथितं खादामि सारं खादामि व्यञ्जनं खादामि व्यञ्जनं पोलिकां खादामि सारः क्वथितं व्यञ्जनं लवणं भोजनस्य अन्ते तक्रं पिबामि अहं भोजनस्य अन्ते तक्रं पिबामि अर्थः ज्ञायते बहु समीचीनं वयम् इदानीम् एकं सुभाषितं शृणुमः छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव वृक्षाः सत्पुरुषा इव वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति अस्मिन् सुभाषिते सुभाषितकारः वदति वृक्षाः सत्पुरुषाः इव वृक्षाः सत्पुरुषाः यथा परोपकारं कुर्वन्ति तथैव कुर्वन्ति कथम् इत्युक्ते वृक्षाः स्वयम् आतपे तिष्ठन्ति
स्वयं कष्टम् अनुभवन्ति, किन्तु अन्येषां जनानां छायां कल्पयन्ति, छायाम् अन्यस्य कुर्वन्ति, तिष्ठन्ति स्वयम् आतपे। तस्मिन् वृक्षे यानि फलानि भवन्ति तानि फलानि अपि वृक्षाः स्वयं न खादन्ति, फलान्यपि परार्थाय। एवमेव सत्पुरुषाः यत् सम्पादयन्ति तदपि अन्येषां निमित्तं, समाजनिमित्तमेव ते तस्य उपयोगं कुर्वन्ति। अतः वृक्षाः सत्पुरुषाः इव। इसका तात्पर्य है, जैसे वृक्ष स्वयं धूप में खड़ा रह के दूसरों को छाया देता है तथा अपने फल दूसरों के लिए देता है, वैसे ही सत्पुरुष स्वयं कष्ट सहन करके दूसरों की सहायता करते हैं। अहम् इदानीम् एकां लघुकथां वदामि। सरला कथा अस्ति, सावधानेन शृण्वन्तु। कश्चन ग्रामः आसीत्। तस्मिन् ग्रामे एकः पण्डितः आसीत्। सः महान् विद्वान्, अनेकेषु शास्त्रेषु निष्णातः आसीत्। सः प्रतिदिनम् अध्ययनं करोति, अध्यापनम् अपि करोति, प्रतिदिनं पाठनं करोति। दूरतः अपि छात्राः प्रतिदिनं तस्य समीपम् आगत्य शिक्षणं प्राप्नुवन्ति, प्रतिदिनं पाठार्थम् आगच्छन्ति। तस्य पण्डितस्य एकः एव पुत्रः आसीत्। पुत्रस्य विषये पण्डितस्य महती प्रीतिः आसीत्। सः पुत्रः अपि सम्यक् पठति स्म। एकस्मिन् दिने छात्राः यथा पूर्वं गुरोः समीपम् आगतवन्तः। गुरुः तान् सर्वान् यथा पूर्वं पाठितवान्। व्याकरणं वा न्यायशास्त्रं वा किञ्चित् शास्त्रं सः सर्वान् छात्रान् यथा पूर्वं पाठितवान्। छात्राः सर्वे पाठं श्रुत्वा सन्तुष्टाः स्वग्रामम् अनन्तरं गतवन्तः। सायङ्कालः अभवत्। तस्मिन् दिने अकस्मात् तस्य पण्डितस्य पुत्रस्य महान् ज्वरः आगतः। सः औषधम् आनीतवान्, परन्तु प्रयोजनं नाभवत्। रात्रिसमये सः बालकः मृतः एव अभवत्। पण्डितस्य एकः एव पुत्रः, सः पुत्रः अपि मृतः अभवत्। पण्डितस्य महत् दुःखं जातं। सहजं सः बहु दुःखेन एव पुत्रस्य कार्याणि यानि करणीयानि तानि सर्वाणि कृतवान्। तस्य शिष्याः सर्वे अन्यग्रामेषु निवसन्ति। ते एतां वार्तां न जानन्ति। अनन्तरदिने प्रातःकाले ते सर्वे यथापूर्वं पाठार्थम् आगतवन्तः। गुरुः दृष्टवान्। सर्वे छात्राः पाठार्थम् आगतवन्तः। अनुक्षणं गुरुः स्वस्थाने उपविष्टवान्, सर्वानपि पाठितवान्। प्रतिदिनं यथा पाठयति तथैव 1 घण्टापर्यन्तं पाठनं कृतवान्। पाठः समाप्तः। छात्राः सर्वे गुरोः पुत्रं न दृष्टवन्तः। अद्य पुत्रः न दृश्यते, कुत्र इति तेषां संशयः अभवत्। ते गुरुं पृष्टवन्तः, भवतः पुत्रः कुत्र इति। तदा गुरुः पूर्वदिने प्रवृत्तं सर्वम् उक्तवान्। छात्राः उक्तवन्तः, कीदृशः भवान्, किमर्थम् अस्मान् पूर्वमेव न उक्तवान्?
तदा गुरुः उक्तवान् भवन्तः सर्वे दूरदूरग्रामतः पाठं श्रोतुम् आगतवन्तः। एतावन्तः शिष्याः दूरतः पाठं श्रोतुम् आगतवन्तः। अहं पाठं न करोमि चेत् भवतां सर्वेषां समयः व्यर्थः न भवति। अतः पाठनं मम धर्मः इति। वस्तुतः अस्माकं देशे एतादृशाः महात्मानः आसन् ये अत्यन्तकष्टपरिस्थितौ अपि स्वकीयं जीवनं तथैव यापितवन्तः। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः।